प्रिय संस्कृत मित्राणि, नमः संस्कृताय। संस्कृत गंगा दारागंज प्रयागराज से मैं सर्वज्ञ भूषण। पारायण गंगा के इस एपिसोड में आज हम लोग लघु सिद्धांत कौमुदी के संज्ञा प्रकरण का वाचन करेंगे। श्री गणेशाय नमः। लघु सिद्धांत कौमुदी नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीं। अथ संज्ञा प्रकरणम्। अ ए उण ऋल ऋक् ए ओं ऐ औच हय वरट लण यमंगणनम झभय घटथश जबगडतश खफ छठथ चटतव कपय शशसर हल। एते माहेश्वराणि सूत्राण्यनादि संज्ञार्थानि एषामन्त्या इतः हकारादिष्वकार उच्चारणार्थः लण् मध्ये त्वित्संज्ञकः हलन्त्यम्। उपदेशे अन्त्यं हलित् स्यात् उपदेश आद्योच्चारणं सूत्रे स्वदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र अदर्शनं लोपः प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात् तस्य लोपः तस्येतो लोपः स्यात् णादयो णाद्यर्थाः आदिरन्त्येन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् यथा अण इति आ ई ऊ वर्णानां संज्ञा एवम् अच हल अल इत्यादयः ऊकालोच्छस्व दीर्घ प्लुतः उश्च ऊश्च ऊश्च वः वाङ्काल इव कालो यस्य सोचक्रमाद् ह्रस्वदीर्घप्लुतसंज्ञा स्यात् सप्रत्येकमुदात्तादिभेदेन त्रिधा उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः सनवविधोऽपि प्रत्येकमनुनासिकत्वानुनासिकत्वाभ्यां द्विधा मुखनासिकावचनोनुनासिकः मुखसहितनासिकया उच्चार्यमाणो वर्णो अनुनासिकसंज्ञा स्यात् तदित्थम् अ ई ऊ रि एषां वर्णानां प्रत्येकम् अष्टादशभेदाः लिवर्णस्य द्वादश तस्य दीर्घाभावात् एचामपि द्वादश तेषां ह्रस्वाभावात् तुल्यस्य प्रयत्नं सवर्णं ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात् ऋल्रीवर्णयोर्मिथस्सावर्ण्यं वाच्यम् अकुहविसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरसानां मूर्धा ऋतुलसानां दन्ताः उपोपद्मानीयानामोष्ठौ यमगणनानान्नासिका च एदयितोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नो द्विधा आभ्यन्तरो बाह्यश्च आद्यः पञ्चधा
स्पृष्ट एषत् स्पृष्ट एषत् विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानां एषत् स्पृष्टं अन्तस्थानां एषत् विवृतं ऊष्मणां विवृतं स्वराणां ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्त्वेकादशधा विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तोऽनुदात्तस्वरितश्चेति खरो विवाराः श्वासा अघोषाश्च हषः संवारा नादाघोषाश्च वर्गाणां प्रथम तृतीय पंचमः यणश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः कादयो मावसानाः स्पर्शाः यणोऽन्तस्थाः शल ऊष्माणः अचस्वराः कख इति कखाभ्यां प्रागर्ध विसर्गसदृशो जिह्वामूलीयः पफ इति पफाभ्यां प्रागर्ध विसर्गसदृश उपध्मानीयः अम् अह इत्यचः परौ अनुस्वार विसर्गौ अनुदित सवर्णस्य च प्रत्ययः प्रतीयते विधीयते इति प्रत्ययः अविधीयमानो अण उदिच्य सवर्णस्य संज्ञा स्यात् अत्रैव अण परेण णकारेण कूचोटो तोपु एते उदितः तदेवम् आ इति अष्टादशानां संज्ञा तथा इकार उकारौ ऋकारस्त्रिंशतः एवं ऋकारोऽपि एचो द्वादशानाम् अनुनासिक अननुनासिक भेदेन यवला द्विधा तेन अनुनासिकास्ते द्वयोर्द्वयोः संज्ञाः परः सन्निकर्षः संहिता वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञस्यात् हलोनन्तराः संयोगः अज्भिः अव्यवहिता हलः संयोगसंज्ञाः स्युः सुप्तिङन्तं पदं सुबन्तं तिङन्तञ्च पदसंज्ञं स्यात् इति संज्ञाप्रकरणम् नमः संस्कृताय नमः संस्कृताय।